विद्यारूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा या देवी सर्वभूतेषु शक्तिरूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा या देवी सर्वभूतेषु बुद्धिरूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा या देवी सर्वभूतेषु लक्ष्मीरूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा सर्वभूतेषु तुष्टिरूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा या देवी सर्वभूतेषु तृष्णारूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा या देवी सर्वभूतेषु शान्तिरूपेण तस्यता नमस्तस्यै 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 नमो नमः स्वाहा भास्कराय धीमहि महातेजाय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा चिरपुत्राय धीमहि अमृततत्त्वाय धीमहि तन्नो चन्द्रः प्रचोदयात् स्वाहा ॐ अंगारकाय धीमहि शक्तिहस्ताय धीमहि तन्नो भागं प्रचोदयात् स्वाहा ॐ गजाननाय धीमहि वाकण्ठाय धीमहि तन्नो बुधः प्रचोदयात् स्वाहा ॐ देवार्चाय धीमहि दिव्यज्ञानाय धीमहि तन्नो बृहस्पति प्रचोदयात् स्वाहा असुराचार्य धीमहि शुक्राचार्य धीमहि तन्नो शुक्रः प्रचोदयात् स्वाहा यज्ञशिक्षासनासन्तो मुच्यन्ते सर्वकीर्तिमे मुच्यते पापाये सर्वशान्तिकारणात् स्वाहा यज्ञशिक्षासनासन्तो मुच्यन्ते सर्वकीर्तिमे मुच्यते पापाये सर्वशान्तिकारणात् स्वाहा साधुत्व मुच्यते सर्वकिलविषये मुच्यते तेन लंकाता जीवशास्त्रकारणात् स्वाहा ओम ब्रह्मार्पणं ब्रह्महविः ब्रह्माहुतं ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना स्वाहा ब्रह्मार्पणं ब्रह्महविः ब्रह्माहुतं ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना स्वाहा ब्रह्मार्पणं ब्रह्महविः ब्रह्माहुतं ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना स्वाहा